ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु छयद्विधिप्रकरणे भवामः। प्रकरणस्यास्य चतुर्थः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् पाठे सर्वादौ विगतपाठे अस्माभिः यद्वार्तिकम् आरब्धं पुरुषाद्वधविकारसमूहतेन कृतेषु सर्वपुरुषाभ्यां णढयोः इति सूत्रसम्बद्धं तस्य वार्तिकस्य विशेषः अस्माभिः दृष्टः भाष्यकारप्रयोगसामर्थ्यात् तेन कृतम् इति तेन इति तृतीयान्तस्य परिनिष्ठितस्य तत्र प्रकृतिद्वन्द्वे यः निवेशः कृतः तस्य भाष्यकारप्रयोगसामर्थ्यात् द्वन्द्वे निवेशः अत्र स्पष्टतार्थः अस्ति, तस्य च भाष्यकारप्रयोगसामर्थ्यात् साधुत्वमपि मन्यते। ततश्च तत्र क्रमशः उदाहरणानि दृष्टानि। पुरुषस्य वधः पौरुषेयः नाम एषु अर्थेषु तत्र तस्येदमित्यनेन अणिप्राप्ते अनेन सूत्रेण ढञ् भवति। पुरुषस्य विकारः अपि पौरुषेयः भवति, तत्र प्राणिरतादिभ्यो इत्यनेन ऐ प्राप्ते अनेन ढञ् भवति। समूहे नाम पुरुषस्य समूहः इत्यत्र अपि तत्र तस्य समूहः इत्यनेन अणि प्राप्ते यत् एनेन ढञ् प्रत्ययः भवति। अपि च तेन कृते ग्रन्थे अणि प्राप्ते अपि तत्र अनेन ढञ् प्रत्ययः भवति। अतः पौरुषेयः इत्येव तत्र प्रयोगः भवति। एवं खलु। तत्र च अग्रन्थे तु प्रसादादौ अप्राप्ते एतेन अण भवति। ग्रन्थार्थे तु तेन कृतमित्यत्र ग्रन्थार्थे तु तत्र तेन कृते ग्रन्थे इत्यस्मिन् अर्थे यः अणप्राप्तः भवति तस्य अणः बाधः भवति, ढञ् प्रत्ययः भवति इति विशेषः अस्माभिः तत्र दृष्टः। तदनन्तरं तत्र माणवचरकाभ्यां खञ् इति सूत्रं पठितं। तत्र माणव इति शब्दात् चरक इति शब्दाच्च तस्मै हितम् इत्यस्मिन् अर्थे माणवाय हितं माणवीनं नाम खप्रत्ययः भवति इति खञ् इति प्रत्ययः भवति। अतः माणवीनम् इति रूपं तत्र सिद्धं भवति। पक्षे चारकीणम् इति च नैव पक्षे न, परन्तु चरकशब्दात् खञ् प्रत्यये सति चारकीणम् इति च रूपं तत्र सिद्धं भवति। समीचीनम्। ततः तदर्थं विकृतेः प्रकृतौ इति सूत्रम् अस्माभिः पठितं। विकृतिवाचकात् चतुर्थ्यन्तात् तदर्थानां प्रकृतवाच्यायां प्रत्ययः स्यात्, नाम यथा विहितं प्रत्ययः भवति इति तस्य अर्थः दृष्टः। अङ्गारेभ्यः एतानि अङ्गारीयाणि काष्ठानि प्राकारीयाः इष्टकाः शङ्कव्यं दारु इत्यादीनि च उदाहरणानि तत्र अस्माभिः साधितानि। ततश्च छदिरुपधिबलेर्ढञ् इति अग्रिमं सूत्रं पठितं। तत्र छदिष् उपधि बलि इति एतेभ्यः शब्देभ्यः क्षन्तभ्यः तदर्थं विकृतेः प्रकृतौ इत्यस्मिन् अर्थे ढञ् इति प्रत्ययः भवति इति अर्थः तत्र दृष्टः। छादिशयाणि इमानि तृणानि इति उदाहरणं दृष्टं। बालेयाः इमे तण्डुलाः इति उदाहरणान्तरं दृष्टम्। उपधिशब्दविषये तु तत्र विशेषः दृष्टः, नाम अत्र तदर्थं विकृतेः प्रकृतौ इत्यस्मिन् अर्थे ढञ् प्रत्ययः न भवति, अपि तु तत्र वार्तिककृता उक्तम् उपधिशब्दात् स्वार्थे इष्यते, नाम अस्मात् तु स्वार्थे एव ढञ् प्रत्ययः इष्यते इत्युक्तं वार्तिकेन। अतः उपधीयते इत्युपधिः रथाङ्गं, नाम उपधिः नाम रथाङ्गं भवति, तदेव औपधेयम् इत्यपि भवति इति तत्र अस्माभिः पठितम्। इति एतावान् विशेषः तत्र तद्धितेषु छयद्विधिप्रकरणस्य चतुर्थे पाठे अस्माभिः दृष्टः।
अधुना तावत् तद्धितेषु छयद्विधिप्रकरणस्यास्य पञ्चमः पाठः आरब्धः भवति। अस्मिन् पाठे सर्वादौ वयम् अग्रिमं सूत्रं पठन्तः स्मः। तच्च भवति एवम्: ऋषभोपानहोर्ण्यः ऋषभोपानहोऽन्यः इति इत्थं वर्तते सूत्रम्। तत्र ऋषभोपानः इति प्रथमं पदं वर्तते। पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। ण्यः इति प्रथमा विभक्तेः एकवचनान्तं पदं भवति। समीचीनं। तत्र तदर्थं विकृतेः प्रकृतौ इति सूत्रम् अनुवर्तते। तस्मै हितमित्यस्मात् तस्मै प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्यादयश्च अधिकाराः अत्र लभ्यन्ते, अनुवर्तन्ते। ततः अत्र सूत्रार्थः कर्तव्यः अस्ति। व्याख्याता किं कथयति तत् पश्यामः। ऋषभ उपानः अनयोः समाहारद्वन्द्वात् पञ्चमी एवं खलु। ऋषभश्च उपानत् च। उपानत् इत्यत्र मूलशब्दः उपानः इति भवति। तर्हि ऋषभश्च उपानत् च ऋषभोपानहौ क्षन्तव्य ऋषभोपानहः यतः समाहारद्वन्द्वः वर्तते खलु, अतः नैव ऋषभोपानहत् इति ऋषभश्च उपानच्च ऋषभोपानत् ऋषभोपानहत् उपानः नैव ऋषभोपानत् सम्यक् ऋषभोपानत् इत्येव। यतः उपानः इति हकारान्तस्य प्रथमाविभक्तेः एकवचने उपानत् इति प्रयोगः भवति खलु। अत्रापि समाहारद्वन्द्वः वर्तते इति कृत्वा नपुंसकलिङ्गम् एकवचनं च भविष्यति। उपानत् ऋषभोपानत् इति प्रथमाविभक्तेः एकवचनं भविष्यति। तस्मात् ऋषभोपानः इति उपानत् इत्यत्र हकारान्तः शब्दः भवति इति पुनरपि अवधानार्थम् अत्र मया उच्यमानं वर्तते। तदेव व्याख्यात्रापि उक्तं। ऋषभः उपानः अनयोः समाहारद्वन्द्वात् पञ्चमी इति। समीचीनं। तर्हि तत्र कथयति सूत्रार्थमग्रे कथयन्नस्ति। ऋषभशब्दात् उपानः शब्दाच्च तादर्थ्यचतुर्थ्यन्तात् तादर्थे चतुर्थी वाच्या इति वयं जानीमः। प्रकृतौ वाच्यायां नाम प्रकृतिरेव अत्रापि वाच्या भवेत् निष्पन्नेन रूपेण ञ प्रत्ययः स्यात् इत्यर्थः। नाम अयं प्रत्ययो भवति इति भावः। सम्यक् इति सूत्रार्थः। मूले उच्यते छस्यापवादः नाम औत्सर्गिकः च प्रत्ययः यः सम्प्राप्तो भवति तस्यायमपवादः इत्यर्थः। सम्यक्। अग्रे उच्यते आर्षभ्यो वत्सः इति। तत्र उच्यते ऋषभाय अयम् इति विग्रहः। कोऽर्थः? ऋषभार्थः इत्यर्थः। कथयति अग्रे यः वत्सः ऋषभावस्थाप्राप्त्यर्थं पोष्यते स एवमुच्यते। एवं खलु। तर्हि अत्र प्रकृतिः का? ऋषभः। आर्षभ्यो नैव। विकृतिः कः? ऋषभः। प्रकृतिः का? वत्सः। वत्सः नाम तस्य बाल्यावस्था अस्ति अधुना। सः ऋषभः कर्तव्यः वर्तते। एवं खलु। ऋषभः नाम तत्र क्षेत्रादिषु कर्षणादिपरं कार्यं यस्मै न दीयते। एवं खलु। अग्रे गत्वा गोषु गर्भाधानादि विशेषकर्मणि एव यस्य प्रयोगः कर्तुमिष्यते सः ऋषभः इति उच्यते। समीचीनं। तदेव। तर्हि यः वत्सः ऋषभावस्था प्राप्त्यर्थं ऋषभावस्था अत्र विकृतिः भवति।
प्रकृतिः तु वत्सः भवति। वत्सशब्दः प्रकृतित्वेन अत्र स्वीक्रियते। समीचीनं। पोष्यते, यस्य पोषणं कुर्मः, नाम एषः ऋषभः भविष्यति, स एवम् उच्यते। सः कः उच्यते? आर्षभ्यः इत्युच्यते। तर्हि आर्षभ्यः पश्यन्तु, प्रथमाविभक्तेः एकवचनं वर्तते, विशिष्टः प्रयोगः। कथं विग्रहः? तत्र तदेव विग्रहः उक्तः एव खलु, ऋषभाय अयम्, अश्वपदविग्रहः। तत्र ऋषभः इति शब्दात् तत्र ञ इति प्रत्ययः, तस्य य अवशिष्यते, सः ञित् वर्तते, आदिवृद्धिः भवति। आदौ तत्र वर्णः वर्तते ऋवर्णः, तस्य स्थाने आर् इति वृद्धिः भवति। अतः आर् आर्षभ य, यस्य चित्तेन अकारलोपः भवति। आर्षभ य, आर्षभ्य सुप्रत्ययः सस्य रुत्वे विसर्गे सति आर्षभ्यो वत्सः इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततः उदाहरणान्तरं प्रस्तूयते। उपानह्यो मुञ्जः इति। उपानह्यो मुञ्जः कथयति अग्रे। उपानहे अयम् इति विग्रहः इति। मुञ्जः नाम घासविशेषः भवति, दार्ढ्यं तस्मिन् भवति, तस्य तदेव शिल्पिभिः उपानः निर्माणं क्रियते पादे धर्तुं, पादरक्षारूपेण। तर्हि तत्र उच्यते उपानहे अयमिति विग्रहः, उपानदर्थः मुञ्जः इत्यर्थः। सम्यक् कथयति। क्वचिद्देशे मुञ्जतृणैरुपानत् क्रियते, नाम क्वचिद्देशे मुञ्जतृणैरपि पादरक्षानिर्माणं क्रियते, उपानः निर्माणं क्रियते इति भावः। एवं खलु। तर्हि तत्र उपानः इति हकारान्तात् शब्दात् ऋषभोपानहो ञः इत्यनेन सूत्रेण ञ इति प्रत्ययः क्रियते, तस्य य अवशिष्यते, आदिवृद्धिः भवति। औपानः य मेलनेन औपानह्य, ततः सुप्रत्ययः सस्य रुत्वे विसर्गे सति औपानह्यः इति रूपं तत्र भवति सिद्धं। सम्यक्। अग्रे कथयति। व्याख्यातः चर्मण्यपीति। चर्मणि अपि अयमेव पूर्वविप्रतिषेधेन, चर्मार्थे अपि चर्मण्यपि अयमेव पूर्वविप्रतिषेधेन, नाम चर्मार्थे अपि अयं ञप्रत्ययः एव पूर्वविप्रतिषेधेन भवति। कथयति औपानह्यं चर्म, एवं खलु। कथयति व्याख्याता। चर्मणि प्रकृतित्वेन, प्रकृतिः यत्र चर्म भवति, विकृतिस्तु उपानत् भवति। प्रकृतित्वेन वाच्ये अयं ञ एव चर्मणोञ अयं चर्मणोञ इति अयं परमपि पूर्वविप्रतिषेधेन बाधित्वा भवति इत्यर्थः। एतच्च उगवादिभ्यः इति सूत्रे भाष्ये स्थितम्। सम्यक्। एवं खलु। विग्रहः तथैव। कथम्? उपानहे इदं किं चर्म, तत् औपानह्यं चर्म भवति। तर्हि अत्र अग्रिममेव सूत्रं भवति साक्षात् परतः विद्यमानं, किं चर्मणो, तत्रापि तदेव तदर्थं विकृतेः प्रकृतौ इत्यस्मिन् अर्थे प्रत्ययः उच्यते ऐ इति। परन्तु अत्र ऐ नापेक्षितः, ञ एव अपेक्षितः। अतः प्रकृते अत्र उपानः शब्दात् तत्र प्रकृतिभूतं चर्म यदा विवक्षितं भवति तदा चर्मणो इत्यनेन ऐ परमपि प्रबाध्य पूर्वं ञ इति प्रत्ययः एव प्रवर्तते। कुतः? पूर्वविप्रतिषेधेन, विप्रतिषेधे परं कार्यम् इति सूत्रेण तत्र परं शब्दः इष्टसिद्ध्यर्थवाचकः इति अस्माभिः ग्रन्थारम्भात् पठ्यमानं वर्तते। अर्थात् विप्रतिषेधे परं कार्यम् इत्यादि सूत्रेभ्यः आरभ्य पठन्तः स्मः, शृण्वन्तः स्मः। अतः अत्रापि प्रयोगं दृष्ट्वा तत्र तन्नाम
पूर्वप्रतिषेधेन पूर्वस्य ञ इति प्रत्ययस्य एव चर्मप्रकृतौ विवक्षितायामपि ञ इति प्रत्ययः एव भवति इत्यर्थः। अतः औपानह्यं चर्म इति रूपं तत्र भवति सिद्धम्। तदेव व्याख्याता कथयति। इति च अस्माभिः न उच्यते, एतच्च उगवादिभ्यः इति सूत्रे भाष्ये स्थितम्। अस्मिन् सूत्रे भाष्ये इदम् उक्तं वर्तते। अतः सः सिद्धान्तः अत्र उच्यमानः अस्ति अस्माभिः तावदेव। अग्रे कथयति औपानह्यमिति कथयति उपानदर्थं चर्म इत्यर्थः। नाम इदं चर्म औपानह्यं नाम उपानदर्थं नाम उपानहः निर्माणार्थं वर्तते इति भावः। समीचीनम्। इति अयं विशेषः एतत् सूत्रगतः भवति। अग्रे सूत्रं वर्तते चर्मणो इति। तत्र चर्मणः इति पञ्चम्यन्तं पदं भवति। चर्मन् इति शब्दस्य नपुंसकलिङ्गे अयं शब्दो भवति इति वयं जानीमः। ऐं ऐं इति विधीयमानं प्रथमान्तं भवति। समीचीनम्। तत्र प्रकृतसूत्रं प्रति तदर्थं विकृतेः प्रकृतौ इति सूत्रम् अनुवर्तते। तस्मै हितमिति इत्यतः तस्मै इति अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इति च सर्वम् अनुवर्तते। सम्यक्। सूत्रकारेण व्याख्यानं कृतं वर्तते, नाम अस्य सूत्रार्थः कृतः वर्तते। सूत्रार्थे प्रवेशात् पूर्वं व्याख्याता किञ्चित् कथयति, तत् पश्यामः। चर्मणः इति षष्ठ्यन्तं विकृतौ अन्वेति। षष्ठ्यन्तमिति कथयति। आमामां षष्ठ्यन्तमेव, पञ्चम्यन्तं न। षष्ठ्यन्तं विकृतौ अन्वेति। तदाह चर्मणो या विकृतिः तद्वाचकादिति। मूले पश्यन्तु। चर्मणः या विकृतिः तद्वाचकात् ऐं स्यात् कथयति। तद्वाचकात् कथयति अग्रे व्याख्याता तादर्थ्यचतुर्थ्यन्तादिति शेषः। ऐं स्यादिति नाम ऐं प्रत्ययः भवति कथयति अग्रे प्रकृतौ वाच्यायामित्यर्थः। तदेव अर्थः पूर्वदेव। तदर्थं विकृतेः प्रकृतौ इति सूत्रं सम्यक् अवगतं चेत् अस्य अवगमने यः कोऽपि क्लेशः एव नास्ति। सम्यक्। प्रकृतौ वाच्यायाम् एवं खलु। ततः सूत्रार्थः ज्ञातः। उदाहरणमुच्यते। वर्ध्यै इदं वार्ध्रं चर्म। वर्ध्यै तर्हि वर्ध्रि इति अस्ति मूलशब्दः अत्र इकारान्तः स्त्रीलिङ्गे। ईकारान्तः नैव ईकारान्तः वर्ध्री तस्य यथा भवति भवत्यै वर्ध्री वर्ध्यै चतुर्थी एकवचनं तादर्थे चतुर्थी च अत्र वर्तते। तादर्थे चतुर्थी वाच्या इत्यनेन सम्यक् उच्यते। वृधेः औणादिके ष्ट्रै नाम अत्र वृधधातुः भवति। तस्मात् औणादिकः ष्ट्रन् प्रत्ययः भवति। तस्य ष्ट्रा इति वस्तुतः त्रा इत्येव अवशिष्टं भवति। षकारस्य तु इति संज्ञा भवति। निमित्तापाये नैमित्तिकस्याप्यपायः इति कृत्वा टकारोऽपि न तिष्ठति, यः ष्टुत्वबलात् लब्धः भवति। वस्तुतः त्रा इत्येव अवशिष्टम् अत्र भवति। सम्यक्। तर्हि किं जायते? वृद् त्रा एवं खलु। ष्ट्रन् इत्यस्य त्र इत्येव खलु अवशिष्यते। अतः वृद् त्र इत्यवस्थायां तत्र धातोः गुणः भवति पुगन्तलघुपदस्य च। वर्ध त्र एवं खलु। तत्र वर्धत्र इत्यवस्थायां यः धकारः वर्तते सः नापेक्षितः खलु अत्र। अथवा
ष्ट्रन् इत्यत्र यः तकारः वर्तते सः न अपेक्षितः। अत एव वर्ध्रा इति शब्दः लप्स्यते। परन्तु तेषां लोपः कथम् इत्यपि खलु द्रष्टव्यम्। औणादिकः ष्ट्रन् च एषः वर्तते। एवं खलु। तर्हि बाहुलकादेव अत्र धकारस्य लोपः नैव, धकारस्य तु न भविष्यति, ष्ट्रनि तकारस्यापि लोपः मन्तव्यः वा इति वा। हलः यमां हलो यमां यमिलोपः इत्यपि अत्र न सङ्गच्छते खलु। व र ध त र हल्कः रेफः। हलः यमां धवर्णः यं प्रत्याहारे आगच्छति वा। हयव्रटनं यमगणनं झमै यमगणनं हयव्रट यमगणनं नागच्छति खलु। तर्हि प्रकृते यः तकारः तस्य लोपः कथं स्यात् इति जायते अत्र जिज्ञासा। यतः ष्ट्रन् इत्यस्य तु र एव अवशिष्यते। र ष्ट्रन् नैव त्र अवशिष्यते। एवं खलु। र अपि न त्र इति अवशिष्यते। वा न वा। तर्हि स्थितिः का अस्ति। धातुः तु एतेन वृद्ध स्वीकृतः। वृद्ध त्र एवं किल। आम्, अत्र चिन्त्यते यत् झरोझरि सवर्णे इत्यनेन पूर्वधकारस्य लोपः स्यात्। वा न वा। यतः धातोः गुणः कृतः खलु। तदनन्तरं का स्थितिः लब्धः। तदनन्तरं वर् ध धातोः धकारः वर् ध ततश्च त्र ष्ट्रन् इत्यस्य त्र इति अवशिष्यते खलु। तर तदनन्तरं झषस्तथोर्धोधः इत्यनेन सूत्रेण त्र इत्यस्य यः तकारः तस्य धकारः। का स्थितिः लब्धा। वर् ध ध त र इत्यवस्थायां झरोझरि सवर्ण इत्यनेन पूर्वधकारस्य विकल्पेन लोपः स्यात्। एवं खलु। तत्र वर् ध र अ वर्ध्र इति सिद्ध्येत। यत्र पूर्वधकारस्य लोपः यस्मिन् पक्षे न स्यात् तर्हि तत्र झलां जष्टषि इत्यनेन सूत्रेण जष्ट्वेन तस्य दकारोऽपि स्यात्। अतः दकारयुक्तः अपि अत्र प्रयोगः स्यात् इति चिन्तयामि। वर्ध्र इत्यपि स्यात् वर्ध्र इत्यपि स्यात् इति मम भाति। अत्र कश्चन दोषः स्यात् यदि भवन्तः सुधियः तत् परिष्कुर्वन्ति मामपि च सूचयन्ति। भवतु नाम। आम्, ष्ट्रनि वर्ध्रशब्दः इति उक्तं। कथयति अग्रे टित्वात् ङीप्। एवं खलु। वर्ध्र इ यतः ष्ट्रन् इति टित् वर्तते अतः कृत्वा ष्ट्रन् सत्यं। टित्वात् न ष्ट्रन् तर्हि ष्ट्रन् यदि टित् वर्तते क्षणमेकं तर्हि तु अत्र यः टकारः सः इत्संज्ञकः वर्तते। वा न वा। यदि तत्र टकारः तर्हि तु सः तत्र नास्ति इत्येव खलु अर्थः। तर्हि तत्र तकारोऽपि नास्ति इत्येव। तत्र तर्हि र केवलः वर्तते। तथा चेत् वर्ध्र इत्येव स्यात्। तर्हि औणादिके ष्ट्रनि अस्मिन् टकारः इत्संज्ञकः अस्ति इति व्याख्याता प्रतिपादयति। यद्यपि मया एतावता तादृशः ष्ट्रन् न दृष्टः यः टित् स्यात्। सः षित् भवति नित् च भवति तावदेव। यतः तत्र त इति अपेक्षितः भवति। यतः पत्र इति रूपं वर्तते। तत्र पतृ धातोः ष्ट्रन् इति प्रत्ययः भवति। पत्र तकारद्वययुक्तः प्रयोगः सः सिद्धः भवति। अतः टित् अयं नास्ति इत्यपि मम अत्र भाति। प्रकारान्तरेण वा अत्र जातिलक्षणः ङीष् वा अथवा अन्यविधरीत्या अत्र स्त्रीप्रत्ययः आनयः इति सद्यः मम भाति।
एवं खलु। परन्तु तत्त्वबोधिनीकारं पश्यामः, सः कथयति पश्यन्तु। वृधिवपिभ्याम् इति रन् प्रत्यये आम्, एषः सम्यक् कथयति। एवं खलु। वर्ध्यै इति कथयति। वृद्धिवपिभ्याम् इति रन् प्रत्ययः, नाम वृद्धि इति धातोः रन् प्रत्ययः, वृद्ध रा गुणः भवति, वर्ध रा वर्ध्र सिद्ध्यति। एवं चेत् क्लेशः एव नास्ति। वर्ध्रशब्दः आद्युदात्तश्चर्मवाची, तस्य विकारः इत्यण्। आम्, नाम वर्ध्र इति शब्दात् तस्य विकारः इत्यस्मिन् अर्थे अण् प्रत्ययः वक्तव्यः। वर्ध्र अण् आदिवृद्धि, वार्ध्र अलोपः वार्ध्र इति रूपं सिद्धं भवति। तदनन्तरं टिड्ढाणयद्वयसजित्यनेन ङि प्रत्ययः अत्र भवितुम् अर्हति। अतः वार्ध्र इ वार्ध्री सुप्रत्ययः हल्ङ्यादिनासोर्लोपः वार्ध्री इति रूपं सिद्धं भवति। अतः अधुना वयं निश्चयेन कथयितुं शक्नुमः यत् वासुदेवदीक्षितमहोदयः तत्र बालमनोरमायां सुभ्रान्तः, नाम सम्यक्तया अथवा सम्भ्रान्तः, सम्यक्तया भ्रान्तः वर्ध्र इति शब्दस्य रूपसिद्धिकथनवेलायां ष्ट्रन् कदापि टित् न भवति। अतः निश्चयेन तेन असङ्गतः प्रकारः एषः अत्र उक्तः वर्तते। परन्तु तत्त्वबोधिनीकारेण सम्यक्तया अस्माकं मार्गदर्शनं कृतं, भ्रमाश्च वारिताः। सम्यक्, उत्तमम्। अस्तु, तर्हि वर्ध्रीति रूपं तु सिद्धम् अस्माकम्। अग्रे कथयति व्याख्याता। चिन्ता नास्ति, एवं रीत्या दोषाः जायन्ते, महतामपि जायन्ते, परन्तु एतेन अस्माकं वा आत्मपरीक्षणस्य अवसरः लभ्यते यद् वयं कियता प्रामाण्येन पठन्तः स्मः इति। भवतु नाम, तर्हि तत्त्वबोधिनीकारस्य अनुमोदनेन तत्र अस्माकं पन्थाः कश्चन लब्धः जातः वर्ध्रशब्दस्य वार्ध्री इति शब्दस्य व्युत्पत्तेः विषये। सम्यक्। तर्हि तत्र वार्ध्रीरज्जुः तस्यै, अपि च परन्तु क्लेशः इतोपि न परिहृतः इति भाति मम। तत्र तत्त्वबोधिनीकारः इतोपि द्रष्टव्यः अस्ति। पश्यन्तु, वार्ध्रीरज्जुः तस्यै, तदनन्तरं कथयति सः वधेः औणादिके ष्ट्रनि तु वध्रीति भवति। वध इति धातुः यदि उच्यते तदा तु वध्री इति भवति। ततः ऐ तु वाध्रं नध्री वध्री वरत्रा स्यात् इत्यमरः। आमां, सम्यक्। सः तु शब्दः एव भिन्नः। वध्री इति शब्दः भिन्नः, वार्ध्री इति शब्दः भिन्नः इति। एवं खलु। परन्तु तर्हि तत्त्वबोधिनीकारस्य पाठानुसारेण तु मूले वर्ध्यै इति कथं सङ्गच्छते इत्यपि अस्ति विषयः। रन् प्रत्यये सः उक्तवान् वर्ध्रशब्दः आद्युदात्तचर्मवाची, तस्य विकारः इत्यण्, टिड्ढाण इति ङीप्, वार्ध्रीरज्जुः तस्यै, वार्ध्रीरज्जुः भवति तस्यै, यद्भवति तद् वार्ध्रं चर्म इति भवति। सम्यक्। यतः वार्ध्री इति शब्दात् ऐ प्रत्ययः कृतश्चेदपि वार्ध्रम् इति रूपं तु सेत्स्यति एव, न वा? वर्ध्री इति शब्दात् अपि ऐ प्रत्ययः कृतः चेदपि वार्ध्रम् इत्येव रूपं सेत्स्यति खलु, वा न वा? तर्हि तत्त्वबोधिनीकारस्य वचनं वा श्रोतव्यं, वार्ध्री इति रूपं यः साधितवान् सः, तत् श्रुत्वा तर्हि मूले अयं पाठः अशुद्धः अस्ति इति वा तत्र अस्माभिः द्रष्टव्यम्। सम्यक्। परन्तु कोशे तत्र वर्ध्री इति शब्दः अपि दृश्यते भोः। यतः अग्रे कथयति वर्ध्री चर्मरज्जुः, अग्रे कोशप्रामाण्यं ददाति कः? बालमनोरमाकारः। पश्यन्तु,
नर्ध्री वर्ध्री वरत्रा स्यातित्यमरः इति। तर्हि क्षणमेकम्, अत्र इतोपि अस्माभिः किं द्रष्टव्यं, वर्ध्री इत्यस्य शब्दस्य अमरकोशव्याख्यायाः प्रसिद्धः व्याख्याता सुधाव्याख्याता किं कथयति तदेकवारं पश्यामः एकक्षणम्। आं, तत्र पश्यन्तु, वर्ध्री इति शब्दविषये नर्ध्री वर्ध्री वर्त्रा स्यात् इत्यत्र सुधाव्याख्या इति प्रसिद्धा व्याख्या भवति, प्रामाणिकव्याख्या च अमरकोशस्य। तत्र कथयति भानुजिदीक्षितमहोदयः, भट्टोजिदीक्षितवर्यस्य एव पुत्रः भवति, सः कथयति वृधुवर्धने नाम इति धातोः वृधि वपिभ्यां रन् इत्यनेन रन् प्रत्ययः भवति। तर्हि वृध र, रनः र अवशिष्यते, गुणः, धातोः गुणः वर्धर वर्ध्रा इति आगतं खलु। तदनन्तरं सः ङीषं कथयति, गौरादित्वात् ङीष् षिद्गौरादिभ्यश्च, अतः वर्ध्री इति सिद्ध्यति। अधुना क्लेशो नास्ति। अतः वर्ध्यै इति यदुक्तं तद् सङ्गच्छते। वस्तुतः वर्ध्यै इति आरम्भं कृत्वा, एवं खलु, तत्त्वबोधिनिकारेणापि विषयः भ्रमे पातितः वर्तते। सः आदौ पश्यन्तु, रन् प्रत्यये वर्धशब्दात् आद्युदात्तश्चर्मवाची तस्य विकारः इत्यण् इति सर्वं कृत्वा तदनन्तरं टिड्ढाण इति अण्, तदनन्तरं वार्ध्री इति रूपं साधितवान्। यद्यपि वार्ध्यै इति पाठान्तरं श्रूयते तत् सत्यं, परन्तु तर्हि तत्त्वबोधिनिकारेण वर्ध्यै इति आरम्भः न कर्तव्यः तत्त्वबोधिनिव्याख्यायां। तस्य पुरतः वार्ध्यै इति पाठः यदि अस्ति तर्हि तेन वार्ध्यै इत्येव वक्तव्यम् इति भावः। समीचीनम्। अतः प्रकृते अमरकोशव्याख्याद्वारा अस्माकं कृते साहाय्यं किञ्चन अत्र लब्धं। सम्यक्। अत्र षिद्गौरादिभ्यश्च इत्यनेन ङीषि सति वार्ध्यै इति रूपं साधनीयं। तथापि बालमनोरमाकारस्य व्युत्पत्तिप्रदर्शनं तु सुतरां न युज्यते, यतः ष्ट्रन् टित् नास्ति। टित्वात् ङीपं सः कथं वा वदन्नस्ति, तत्तु साक्षात् न युज्यते इत्येव। तत्त्वबोधिनिकारेण व्युत्पत्तिः सम्यक् उक्ता, परन्तु वर्ध्यै इति इत्युक्त्वा आरम्भं कुर्वन् अस्ति सः। तथा न, यदि सः वार्ध्री इति रूपं साधयन् अस्ति तर्हि तेन वार्ध्यै इति इत्येव वक्तव्यम्। अथवा मूले यः पाठः उक्तः वर्तते तं पाठम् आदाय वा तेन सङ्गतिः खलु कर्तव्या, परन्तु तथा न सः वदन् अस्ति। अस्तु, ततः आम्, तर्हि वार्ध्यै इदं नैव वर्ध्यै इदम् इत्यस्मिन् विग्रहे वर्ध्री इति शब्दात् अणिसति नैव ऐंसति, चर्मणो ञ इत्यनेन ऐंसति वार्ध्रं चर्म इति रूपं सिद्धं भवति इत्यर्थः। ततः व्याख्यात्रा कोशप्रामाण्यं तु सम्यगेव दत्तं। तत्र नर्ध्री वर्ध्री वरत्रा स्यातित्यमरः वार्ध्यै इति इदमिति पाठान्तरं न वार्ध्यै इदं, तत्र वा इति दीर्घमपि श्रूयते। तथा यदि पाठान्तरं तर्हि तत्त्वबोधिनिकारस्य व्याख्या तत्र युज्यते, तत्र क्लेशो नास्ति। परन्तु तत्त्वबोधिनिकारेण वर्ध्यै इति उक्त्वा नारब्धव्यं, वार्ध्यै इत्येव उक्त्वा आरब्धव्यं यदि तस्य पुरतः तादृशः पाठः वर्तते। यदि तस्य पुरतः वर्ध्यै इत्येव पाठः वर्तते तर्हि तु यथा अमरकोशव्याख्यात्रा व्याख्यातं तद्वद् तेनापि व्याख्या कर्तव्या इति भावः। सम्यक्। अग्रे कथयति, वार्ध्रीति रूपं बालमनोरमाकारः अपि साधयन् अस्ति। किं कथयति, वृधिवपिभ्यां रन् इति वृधे रनि, नाम वृध इति धातोः रनि सति लघुपदगुणे रपरत्वे वर्धशब्दश्चर्मवाचकः, तस्माद्विकारे अणि ङीपि वार्ध्रीरज्जुः, तत्तु तत्त्वबोधिन्यामपि उक्तं। पाठान्तरे वार्ध्री सिद्ध्यति इति तु उक्तं, तत्र क्लेशश्च नास्ति। सम्यक्। परन्तु वर्ध्री इति यः पाठः मूले दृश्यते तदनुगुणं रन्नन्तात् षिद्गौरादिभ्यश्च ङीष् इति वक्तव्यं खलु मुख्यः विषयः। स तु न च तत्त्वबोधिनिकारेण उक्तः न च बालमनोरमाकारेण उक्तः। अतः अत्र ईषद् परिष्कारः अपेक्ष्यते। समीचीनं। वारत्रं चर्म इति अग्रिमम् उदाहरणं वर्तते। वर्त्रा तदेव चर्मणनिर्मितरज्जुविशेषः। वरत्रायै इदम् इत्यस्मिन् विग्रहे वरत्रा इत्यस्मात् शब्दात् तत्र
ऐ प्रत्ययः चर्मणोञ् इत्यनेन भवति। अतः वारत्रं चर्म इदं। सम्यक्। तर्हि चर्मणः विकृतिः अत्र प्रथमे उदाहरणे वर्ध्री, द्वितीये उदाहरणे वरत्रा, तस्मात् ऐ प्रत्ययः भवति। अत एव चर्मणः या विकृतिः तद्वाचकात् ऐ स्यात् इति सूत्रार्थः सङ्गच्छते। समीचीनम्। ततः अत्र अग्रिमं सूत्रमधुना प्रविशामः। अग्रिमं सूत्रं भवति एवं: तदस्य तदस्मिन् स्यादिति। सम्यक्। सूत्रे प्रथमं पदं तत् इति वर्तते, प्रथमान्तं भवति। अस्य इति षष्ठ्यन्तं वर्तते। पुनः तृतीयं पदं तत् इति अस्ति, तत् प्रथमान्तं भवति। अस्मिन् इति अग्रिमं पदं भवति। इदम् इति शब्दस्य सप्तम्यन्तं तत् पदं भवति। स्यात् इति क्रियापदं वर्तते। अस्भुवि इति धातोः विधिलिङ्गकारे प्रथमपुरुषस्य एकवचने इदं क्रियापदं भवति। अन्तिमं पदम् इति पदं भवति। आहत्य तत्, तत्, अस्य, तत्, अस्मिन्, स्यात् इति षट् पदानि अस्मिन् सूत्रे वर्तन्ते इति बोद्धव्यम्। समीचीनम्। तत्र प्रकृतसूत्रं प्रति प्रत्ययः, परश्च, ज्ञाप्रातिपदिकात् तद्धिताः एते अनुवर्तन्ते अधिकाराः। व्याख्याता कथयति तदर्थं विकृतेः प्रकृतौ इति निवृत्तम् इति कैयटाचार्यः एवं कथयति। तदस्य स्यादिति, तदस्मिन् स्यादिति चार्थे सूत्रार्थं कथयन्नस्ति। तदस्य, तत् अस्य स्यात् अथवा तत् अस्मिन् स्यात् इत्यस्मिन् अर्थे प्रथमान्तात् यथा विहितं प्रत्ययः स्यादित्यर्थः। सम्यक्। तत्र कथयति स्यादिति सम्भावने अलमिति चेत्, सम्भावने अलमिति सम्भावने लिङ्, नाम अत्र सम्भावनार्थे लिङ् वर्तते। सम्यक्। तत्र उच्यते, उदाह्रियते, प्रकार आसां, मूले पश्यन्तु, प्राकारः, प्रकारः प्राकारः आसाम् इष्टकानां स्यात् प्राकारीयाः इष्टकाः इति। सम्भावनार्थे अत्र सम्भावने चेत् सिद्धः प्रयोगे इति पठिष्यते, लकारार्थे पठिष्यते। अतः सम्भावनार्थे अत्र लिङ् वर्तते, स्यात् इति। अतः प्राकारः आसाम् इष्टिकानां स्यात् इत्युच्यते। नाम सम्भाव्यते दृष्ट्वा प्राकारं दृष्ट्वा, नाम आसाम् इष्टिका, नाम अमुकेष्टकानां स्यादिति, आसाम् इष्टकानां स्यादिति प्राकारीयाः इष्टकाः। सम्यक्। तत्र प्रथमान्तं किं? प्राकारशब्दः, तस्मात् छ प्रत्ययः औत्सर्गिकः। प्राकार छ, ईयादेशः, प्राकार ईय, यस्य चैत्यनेन रेफोत्रवर्तिनः अकारस्य लोपः। प्राकारीय, प्राकारीय, सुप्रत्ययः सस्य रुक्ते विसर्गे सति प्राकारीयः इति रूपं भवति तत्र सिद्धम्। सम्यक्। बहुवचने प्राकारीयाः। व्याख्याता कथयति प्राकारशब्दात् प्रथमान्तात् छः इष्टकाः प्रत्ययार्थः, नाम प्रत्ययार्थः अत्र इष्टकाः इति भवति। प्राकारपर्याप्ताः इष्टकाः इति यावत्, नाम प्राकाराय इमाः इष्टकाः पर्याप्ताः सन्ति इति भावः उदाहरणस्य भवति इति। नाम एताभिः इष्टकाभिः अयं प्राकारः अथवा एतावान् प्राकारः अयं निर्मातुं शक्यः इति भावः। अग्रे उदाह्रियते, प्रासादीयन्दार्विति। मूले पश्यन्तु, प्रासादीयन्दारु कथं विग्रहः? प्रासादः अस्य स्यात् इति विग्रहः। सम्भावने अत्र लिङ् अस्ति। तदस्यास्त्यस्मिन् इति मतुपुत् अत्र च विद्यमाने अर्थे अयमेव भेदः। सम्यक्। यतः अत्र सम्भावने स्यादिति वर्तते। उच्यते प्रासादः अस्य स्यादिति विग्रहः। तर्हि तदेव प्रासादपर्याप्तमिति यावत्, नाम अस्य प्रासादस्य निर्माणाय इदं दारु पर्याप्तं स्यादिति भावः। तर्हि प्रासादशब्दात् तदेव छप्रत्ययः, ईयादेशः, अलोपः, प्रासादीय दारु इति नपुंसकलिङ्गे भवति। अतः सुप्रत्ययः आगच्छति, तस्य स्थाने अं पूर्वरूपं च विधाय प्रासादीयम् इति रूपं भवति इत्यर्थः। अग्रे उच्यते प्राकारीयो देश इति। मूले पश्यन्तु उदाहरणं, प्राकारः अस्मिन् स्यात् इति प्राकारीयो देशः। प्राकारशब्दात्
उदाहरणं तु सर्वत्र प्राकारीयं प्राकारः इत्येव स्वीकृतं। वयम् अन्यदपि अत्र अन्यमपि शब्दम् अत्र स्वीकृत्य उदाहरणं निर्मातुं शक्नुमः, क्लेशो नास्ति। एवं खलु? तर्हि प्रकृते किमुच्यते इति चेत् प्राकारः अस्मिन् स्यात्, प्राकारः अस्मिन् स्यात् प्राकारीयो देशः इति। तर्हि अत्रापि प्राकार इति प्रथमान्तात् छप् प्रत्ययः तदेव ईयादेशः, अन्या सर्वापि प्रक्रिया पूर्वदेव प्राकारीयः इति रूपं सिद्धं भवति। सम्यक्। तत्र कथयति प्रायेण प्राकारः अस्मिन् देशे सम्भाव्यते इत्यर्थः। नाम प्राकारः प्रायेण अस्मिन् देशे सम्भाव्यते, अस्मिन् देशे भवति इति उदाहरणस्य अर्थो भवति। सम्यक्। अतः अयं देशः प्राकारीयः देशः वर्तते। समीचीनम्। अर्थस्तु सः तदस्य स्यात् तदस्मिन् स्यात् इति वा अर्थः स्वीक्रियते। सम्यक्। कथयति अग्रे देश तद्योग्यपाषाण इष्टकादिबहुलत्वादिति भावः। देशस्य क्षन्तव्यः, देशस्य नाम पूर्वं किमुक्तं प्रायेण प्राकारः अस्मिन् देशे सम्भाव्यते इत्यर्थः इति खलु उक्तं। कुतः एवमुच्यते? यतः तत्र देशस्य तद्योग्यपाषाण, तद्योग नाम प्राकारयोग्यपाषाण इष्टकादिबहुलत्वादिति भावः। नाम अस्मिन् देशे अस्य प्राकारस्य निर्माणाय बाहुल्येन अर्थात् पर्याप्ततया पाषाणादिकम् इष्टकादिकं सर्वं लभ्यते, रॉ मेटीरियल् इति यदा आङ्ग्लभाषायाम् उच्यते। अतः अयं देशः प्राकारीयः देशः भवति इत्युच्यते। एवं खलु? कथयति अनेन तदर्थं विकृतेः इति अनुवृत्तौ इह न स्यादिति सूचितम्। नाम तदर्थं विकृतेः प्रकृतौ इति ततः तदर्थं विकृतेः इति इत्यस्य अनुवर्तनम् अत्र न भवति इति एतादृश उदाहरणदानेन अत्र ज्ञापितं वर्तते इति भावः। अग्रे उच्यते ननु प्रासादः देवदत्तस्य स्यात् इत्यत्र अतिप्रसङ्गः स्यादित्यत आह। नाम प्रासादः देवदत्तस्य तद् अस्य स्यात् इति खलु अर्थः। अतः प्रासादः देवदत्तस्य इत्यस्मिन् अर्थे प्रासादीयो देवदत्तः इत्यपि स्यात्। तर्हि तत्र उच्यते इत्यत आह किमाह इति शब्दो लौकिकीं विवक्षाम् इति मूले पश्यन्तु। इति शब्दः लौकिकीं विवक्षाम् अनुसारयति। तेनेह न प्रासादो देवदत्तस्य स्यादिति। नाम लौकिकीं विवक्षां नाम अग्रे कथयति शिष्टव्यवहारमित्यर्थः। नाम लोके यथा विवक्षा क्रियते, लोके प्रासादः देवदत्तस्य इत्येवं रीत्या विग्रहे प्रासादीयः देवदत्तः अयम् इति नोच्यते। लोके एषः देशः प्रासादीयः, इदं दारु प्रासादीयम्, इमाः इष्टकाः प्रासादीयाः इत्येव व्यवह्रियते। प्रासादः अस्य वर्तते इति कृत्वा अयं देवदत्तः प्रासादीयः इति लोके न व्यवह्रियते। अतः लोके यथा विवक्ष्यते तं विवक्षाम् अनुसारयति एतं छप् प्रत्ययम्। कः इति शब्दः तत् सूत्रे यः उक्तः कः तदस्य तदस्मिन् स्यादिति। अन्यथा इति शब्दस्य अपेक्षा कः? तदस्य तदस्मिन् स्यात् एतावदेव सूत्रं तत्र कथयेत्। अतः इति ग्रहणेन इदं ज्ञापितं वर्तते सूत्रकारेण इति भावः। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः वर्तते तदस्य तदस्मिन् स्यादिति। इदानीम् अग्रिमम् अन्तिमं च सूत्रं प्रकरणस्यास्य अस्माभिः पठ्यते। तच्च एवं परिखायाढञ्। तत्र प्रथमं पदं भवति परिखायाः पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। ढञ् ढञ् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। तत्र तदस्य तस्मिन् स्यादिति इति समग्रमपि सूत्रमनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते।
समीचीनं किं कथयति व्याख्याता तत् पश्यामः। पूर्वसूत्रविषये इति नाम पूर्वं यः अर्थः उक्तः तस्मिन् अर्थे एव परिखा इति शब्दात् ढञ् प्रत्ययः भवति। तत्र तु औत्सर्गिकः छप् प्रत्ययः आसीत्, परन्तु परिखा शब्दात् छप् प्रत्यय छापवादः ढञ् अपेक्षित इति भावः। सम्यक्। ततः अग्रे उच्यते, तत्र उदाहरणमुच्यते, पारिखेयी भूमिरिति। परिखा महागर्तविशेषः परिखा इत्युच्यते, एवं खलु? आम्, तर्हि तत्र उच्यते परिखा अस्याः अस्ति, अस्याम् अस्ति वा इति विग्रहः। अतः तादृशी भूमिः पारिखेयी भूमिः भवति, एवं खलु? नाम यस्य अस्याः परिखा वर्तते इति कृत्वा एषा भूमिः पारिखेयी भूमिः वर्तते, अथवा अस्यां भूमौ परिखा वर्तते इति कृत्वा एषा भूमिः पारिखेयी भूमिः भवति। कथयति अग्रे, परिखायोग्या इत्यर्थः, नाम एषा भूमिः परिखायोग्या वर्तते। सम्यक्। अतः परिखा इति शब्दात् छप् प्रत्ययं प्रबाध्य, परिखा इति प्रथमान्तात्, एवं खलु? छप् प्रत्ययं प्रबाध्य ढञ् प्रत्ययः एतेन भवति। परिखा ढञ्, परिखा ढ, परिखा एय, पारिखा एय, पारिख् एय, पारिखेय ततः टिड्ढाणै द्वयसजित्यनेन ङि प्रत्यये सति पारिखेय इ, पारिखेय् इ, पारिखेयी सुप्रत्ययः हल्ङ्यादिना सोर्लोपे सति पारिखेयी इति रूपं भवति तत्र सिद्धम्। सम्यक्। अग्रे कथयति व्याख्याता, छयतोः पूर्णोऽवधिरिति। मूले कथयति इति तद्धितेषु छयतोः पूर्णः अवधिः, नाम प्रत्ययस्य यत् प्रत्ययस्य च अवधिः पूर्णः। अवधिः नाम सीमा, सम्पूर्णः नाम समाप्तः, एतावत्पर्यन्तमेव आसीत्। परन्तु अस्माभिः किं पठितं, नाम प्रकरणस्यास्य आरम्भे अस्माभिः किं पठितम् इति चेत्, आरम्भे पठितं तेन क्रीतम्, अर्थात् पञ्चमाध्यायस्य प्रथमपादस्य 37 सूत्रं यावत् छयतोरधिकारो भवति, न छप्रत्ययस्य अधिकारः भवति, एवं खलु? यत् प्रत्ययस्यापि तावत्पर्यन्तमेव भवति इति उत्तरसूत्रे उक्तं, परन्तु एतावता तु 17 सूत्राणि एव समाप्तानि वर्तन्ते। कथं तर्हि तेन क्रीतमिति यावदुक्तम् इति चेत् तत्र उच्यते, प्राग्वतेष्ठं, व्याख्यातारं पश्यन्तु, प्राग्वतेष्ठं इत्यारभ्य, नाम अग्रिममेव सूत्रं यद् वर्तते 18 इत्यारभ्य द्वित्रिपूर्वादञ्च इत्यन्तैः सूत्रैः, एवं खलु? तत्र इदं यत् सूत्रं वर्तते द्वित्रिपूर्वादञ्च इति 36 सूत्रं भवति। नाम तेन क्रीतम् इत्यस्मात् साक्षात् प्राक्तनं सूत्रं भवति। द्वित्रिपूर्वादञ्च तत्र कथयति इत्यन्तैः सूत्रैः प्रत्ययविशेषेषु अनुक्रान्तेषु तेन क्रीतमिति पठितम्, एवं खलु? नाम तेन कृतमिति अर्थः पठितः तत्र। नैव अयं न अर्थः, पश्यन्तु पुनः। प्रागुदेष्ठञ् इत्यारभ्य द्वित्रिपूर्वादनच इत्यन्तैः सूत्रैः प्रत्ययविशेषेषु अनुक्रान्तेषु तेन क्रीतम् इति पठितम्, नाम तेन क्रीतमिति अर्थः पठितः इति भाति, एवं खलु? यतोहि तत्र सत्यं सः अर्थः तत्र वर्तते, यतोहि प्राक्रीताच्छः इत्यतः आरभ्य तस्य अधिकारः कृतः खलु, नाम तेन क्रीतम् इत्यतः पूर्वं सः अधिकारो भवति, एवं खलु? तर्हि किं कथयति, इत्यन्तैः सूत्रैः प्रत्ययविशेषेषु अनुक्रान्तेषु तेन क्रीतम् इति पठितम्, एवं खलु? एवं तस्मै हितं तु मध्ये आगतं, तेन क्रीतं तु अग्रे आगमिष्यति। तर्हि किमुच्यते, द्वित्रिपूर्वादनच इत्यन्तैः सूत्रैः प्रत्ययविशेषेषु अनुक्रान्तेषु, प्रत्ययविशेषाः ये अनुक्रान्ताः भवन्ति तत्र तेन क्रीतम् इति अपि पठितं, नाम द्वित्रिपूर्वादनच इति सूत्रसमनन्तरं तेन क्रीतम् इति सूत्रं भवति खलु? कथयति,
ततश्च एकवारं समग्रं पठित्वा आगच्छामः। ततश्च प्राक्रीतात् इत्युक्तेष्वपि सूत्रेषु क्षयतोः अनुवृत्तिः कुतोनेति न शङ्क्यं। नाम इतः अग्रे प्राक्रीतात् छः इति उक्तेष्वपि सूत्रेषु, नाम इतः अग्रे सर्वेष्वपि सूत्रेषु क्षयतोः अनुवृत्तिः कुतः न, नाम छप् प्रत्ययस्य यत् प्रत्ययस्य अनुवृत्तिः कुतः न स्यात् इति न शङ्कनीयं। कुतः? प्रत्ययविशेषाणां श्रवणे तयोः अनुवृत्त्यसम्भवादिति भावः। नाम इतः अग्रे विशिष्टाः प्रत्ययाः वक्ष्यन्ते। कुतः? प्राग्वतेष्ठञ् इत्यतः आरभ्य विशिष्टाः प्रत्ययाः तत्तच्छब्दात् वक्ष्यन्ते। अतः तत्र छप् प्रत्ययाय वा यत् प्रत्ययाय वा अवकाशः एव नास्ति। वा न? अतः इतः अग्रे विशिष्टाः ये प्रत्ययाः भवन्ति तैः छप् प्रत्ययस्य यत् प्रत्ययस्य च उभयोः अपि तत्र बाधः भवति, प्रवृत्तिः न भवति। यथा आरहात् गोगोच्छ संख्या परिमाणा ठक्, तत्र ठक् वक्ष्यते। प्राग्वतेष्ठञ् इत्यतः ठञः अधिकारः आरब्धः भविष्यति। अतः तत्र तर्हि प्रश्नः उत्पद्यते, किमर्थं प्राक्रीतात् इत्युक्तम् इति चेत् तद् प्रायः लाघवदृष्ट्या वा उक्तं स्यात्। यथा ततः पूर्वं कथयामि, तत्र प्राग्वतेष्ठञ् अथवा आरहात् गोगुच्छ इत्यादि यदि उच्येत तर्हि तेषां तत्र यावत् अवधेः बन्धने अपि तावदेव गौरवं स्यात्। अतः सामान्येन क्रीतात् पूर्वम् इत्येव उक्तवान्। पूर्वं क्व प्राक्रीताच्छः इत्यत्र तत्र मध्ये अपवादः आरप्स्यन्ते। तैः अपवादैः स्वयमेव, नाम परिखायाढञ इत्यनन्तरं विद्यमानैः सूत्रैः स्वयमेव एतयोः द्वयोः, नाम क्षयतोः इतः ततः अग्रे गमने अवरोधः करिष्यते। समीचीनम्। परन्तु एषा पङ्क्तिः या उक्ता खलु व्याख्यातः, प्राग्वतेष्ठञ् इत्यारभ्य द्वित्रिपूर्वादनचित्यन्तैः सूत्रैः प्रत्ययविशेषेषु अनुक्रान्तेषु तेन क्रीतम् इति पठितम्। सत्यम्, अर्थः तु अग्रेपि भवितुमर्हति। यथा अस्माकं छ प्रत्ययः आदौ पठितः वा न वा? परन्तु तस्मै हितमिति तस्य अर्थः किञ्चिदग्रे गत्वा पठितः। परन्तु अन्तर्भावः तु तस्मै हितम् इत्यस्य छाधिकारे एव खलु। एवमेव तेन क्रीतम् इति यः अर्थः सः ठञधिकारे एव अन्तर्भविष्यति इति भावः। अतः तदनन्तरम् उक्तवान्, ततश्च प्राक्रीतात् इत्युक्तेष्वपि सूत्रेषु क्षयतोः अनुवृत्तिः कुतो नेति शङ्क्यं। नाम तावत्पर्यन्तेषु क्षयतोः अपि अनुवर्तनं स्यात् खलु, प्राक्रीताच्छ इति उक्तम् अस्ति खलु। तर्हि तत्र उच्यते प्रत्ययविशेषाणां श्रवणे तयोः अनुवृत्तिः सम्भवः। नाम अग्रे विशिष्टाः प्रत्ययाः आरप्स्यन्ते, अनयोः अपवादभूताः। तेषां प्रत्ययानां कारणात् क्षयतोः अग्रे अवरोधः क्रियते, तेषाम् अग्रे गमनम् एव न भवति इति भावः। समीचीनम्। इति एतावान् विशेषः परिखायाढञ इति सूत्रगतः अपि भवति। तद्धितेषु क्षयतोः पूर्णः अवधिः इति यद् मूले उक्तं ग्रन्थकारेण तस्यापि समन्वयनं कृतं भवति। व्याख्याताग्रे कथयति इति तद्धितेषु क्षयतोरवधिः इति। समीचीनम्। एवञ्च तद्धितेषु क्षयद्विधिप्रकरणमपि सम्पन्नतां गतम्। क्षयद्विधिप्रकरणस्यास्य च पञ्चमः अन्तिमः च पाठः अयम् अपि सम्पन्नतां गतः। अत्रैव उपसंहरामः एतत् प्रकरणम् एतं पाठं च मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः।